हरिः ॐ। संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत्। सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तम्। श्रेयो वसीय आयत्सम्भूतं भूतम्। चित्रः केतुः प्रभानाभान् सम्भान्। ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन्। रोचनो रोचमानः शोभनः शोभमानः कल्याणः। दर्शा दृष्ट्वा दर्शता विश्वरूपा सुदर्शना। आप्यायमानाप्यायमानाप्याया सूनृतेरा। आपूर्यमाना पूर्यमाना पूरयन्ती पूर्णा पौर्णमासी। दाता प्रदाता नन्दो मोदप्रमोदः। आवेशयन्निवेशयन् संवेशनः सगुंशान्तः शान्तः। आभवन् प्रभवन् सम्भवन् सम्भूतो भूतः। प्रस्तुतं विष्टुतगुंसग्स्तुतं कल्याणं विश्वरूपम्। शुक्रममृतं तेजस्वि तेजः समिद्धम्। अरुणं भानुमन्मरीचिमदभितपत्तपस्वत्। सविता प्रसविता दीप्तो दीपयन् दीप्यमानः। ज्वलन् ज्वलिता तपन् वितपन् सन्तपन्। रोचनो रोचमानः शुम्भो शुम्भमानो वामः। सुता सुन्वते प्रसुता सूयमानाभिषूयमाना। पीती प्रपासन् प्रातृप्तिस्तर्पयन्ति। कान्ता काम्या कामजाता युष्मती कामदुघा। अभिशास्तानुमन्तानन्दो मोदः प्रमोदः। आसादयन् निषादयन् सगुंसादनः सगुंसन्नः सन्नः। आभोर्विभोः प्रभोः शम्भोर्भुवः। पवित्रम् पवयिष्यन् पूतो मेध्यः। यशो यशस्वानायुरमृतः। जीवो जीविष्यन् स्वर्गो लोकः। सहस्वान् सहीयानोजस्वान् सहमानः। जयन्नभिजयन् सुद्रविनो द्रविनोदाः। आर्द्रपवित्रो हरिकेशो मोदप्रमोदः। अरुणोऽरुणरजाः पुण्डरीको विश्वजिदभिजित्। आर्द्रः पिन्वमानोऽन्नवान् रसवाणिरावान्। सर्वौषधः सम्भरो महस्वान्। ये जत्काजो वत्काः क्षुल्लकाश्यपिविष्टकाः। सरिस्रराः सुशेरवः अजिरासो गमिष्णवः। इदानीं तदानीमेतर्हि क्षिप्रमजिरम्। आशुर्निमेषः फणो द्रवन्नतिद्रवन्। त्वरग्स्त्वरमाण आशुरासीयाञ्जवः। अग्निष्टोममुख्योऽतिरात्रो द्विरात्रस्त्रिरात्रश्चतुरात्रः। अग्निर्ऋतुः सूर्य ऋतुश्चन्द्रमा ऋतुः। प्रजापतिः संवत्सरो महान्कः। भूरग्निम् च पृथिवीम् च माम् च। त्रिगश्च लोकान् संवत्सरम् च। प्रजापतिस्त्वा सादयतु। तया देवतयाङ्गिरस्वध्रुवासीद। भुवो वायुम् चान्तरिक्षम् च माम् च। त्रिगश्च लोकान् संवत्सरम् च। प्रजापतिस्त्वा सादयतु। तया देवतयाङ्गिरस्वध्रुवासीद। स्वरादित्यम् च दिवम् च माम् च। त्रिगश्च लोकान् संवत्सरम् च। प्रजापतिस्त्वा सादयतु। तया देवतयाङ्गिरस्वध्रुवासीद। भूर्भुवस्वश्चन्द्रमसम् च दिशश्च माम् च। त्रिगश्च लोकान् संवत्सरम् च। प्रजापतिस्त्वा सादयतु। तया देवतयाङ्गिरस्वध्रुवासीद। त्वमेव त्वाम् वेत्थयोऽसि सोऽसि त्वमेव त्वामचैषीः। चितश्चासि सञ्चितश्चास्यग्ने एतावागश्चासि भूयागश्चास्यग्ने। यत्ते अग्ने न्यूनम् यदुतेऽतिरिक्तम् आदित्यास्तदङ्गिरसश्चिन्वन्तु। विश्वे ते देवाश्चितिमा पूरयन्तु। चितश्चासि सञ्चितश्चास्यग्ने एतावागश्चासि भूयागश्चास्यग्ने। माते अग्ने च येन माति च येनायुरावृक्षि। सर्वेषाम् ज्योतिषा ज्योतिर्यदता उदेति। तपसो जातमनिभृष्टमोजः तत्ते ज्योतिरिष्टके। तेन मे तप तेन मे ज्वल तेन मे दीदिः। यावद्देवाः यावदसाति सूर्यः यावदुतापि ब्रह्मा। संवत्सरोऽसि परिवत्सरोऽसि इदावत्सरोऽसि दुवत्सरोऽसि यद्वत्सरोऽसि वत्सरोऽसि। तस्य ते वसन्तः शिरः ग्रीष्मो दक्षिणः पक्षः वर्षाः पुच्छम् शरदुत्तरः पक्षः हेमन्तो मध्यम् पूर्वपक्षाश्चितयः अपरपक्षाः पुरीषम् अहोरात्राणीष्टकाः। ऋषभोऽसि स्वर्गो लोकः यस्याम् दिशि महीयसे ततो नो मह आवह। वायुर्भूत्वा सर्वादिश आवाहि सर्वादिशो नु विवाहि सर्वादिशो नु संवाहि। चित्याचितिमा पृण अचित्याचितिमा पृण। चितसि समुद्रयोनिः इन्दुर्दक्षस्येन धृता वा हिरण्यपक्षः शकुनो भुरण्युः। महान् सधस्ते ध्रुव आनिषत्तः। नमस्ते अस्तु मामाहि गुंसीः। येति प्रेति वीति समित्युदिति। दिवं मे यच्छ अन्तरिक्षं मे यच्छ पृथिवीं मे यच्छ पृथिवीं मे यच्छ अन्तरिक्षं मे यच्छ दिवं मे यच्छ। अह्ना प्रसारय रात्र्या समच रात्र्या प्रसारय अह्ना समच। कामं प्रसारय कामगुं समच। भूर्भुवस्वः ओजो बलम् ब्रह्मक्षत्रम् यशो महत् सत्यन्तपो नाम रूपममृतम् चक्षुश्रोत्रम् मन आयुः विश्वं यशो महः समन्तपोहरोभाः। जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि। सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जम् पुष्टिम् दददभ्यावभृत्सा। राज्ञी विराज्ञी सम्राज्ञी स्वराज्ञी अर्चिशोचिः तपोहरोभाः अग्निरिन्द्रो बृहस्पतिः। विश्वे देवा भुवनस्य गोपाः ते मा सर्वे यशसा सगुं सृजन्तु। असवे स्वाहा वसवे स्वाहा विभुवे स्वाहा विवस्वते स्वाहा अभिभुवे स्वाहाधिपतये स्वाहा दिवां पतये स्वाहा गुंहस्पत्याय स्वाहा चाक्षुष्मत्याय स्वाहा ज्योतिष्मत्याय स्वाहा राज्ञे स्वाहा विराज्ञे स्वाहा सम्राज्ञे स्वाहा स्वराज्ञे स्वाहा शूषाय स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा ज्योतिषे स्वाहा। सगुंसर्पाय स्वाहा। कल्याणाय स्वाहा। अर्जुनाय स्वाहा। विपश्चिते पवमानाय गायत। महीनधारात्यन्धो अर्षति। अगिर्हजीर्णामतिसर्पति त्वचम्। अत्यो न क्रीडन्न सरद्वृषा हरिः। उपयामगृहीतोऽसि मृत्यवे त्वाजुष्टम् गृह्णामि। एष ते योनिर्मृत्यवे त्वा। अपमृत्युमपक्षुधम्। अपेतः शपथम् जहि। अथा नो अग्न आवह। रायस्पोषकम् सहस्रिणम्। ये ते सहस्रमयुतम् पाशाः। मृत्योमर्त्याय हन्तवे। तानि यज्ञस्य मायया सर्वानवयजामहे। भक्षोऽस्यमृतभक्षः। तस्य ते मृत्युपीतस्यामृतवतः। स्वगाकृतस्य मधुमतः। उपहूतस्योपहूतो भक्षयामि। मन्त्राभिभूतिः केतुर्यज्ञानाम् वाक्। असावेहि। अन्धो जागृभिः प्राण। असावेहि। बधिर आक्रन्दयितरपान। असावेहि। अगस्तोस्त्वा चक्षुः। असावेहि। अपादाशो मनः। असावेहि। कवे विप्रचित्ते श्रोत्र। असावेहि। सुहस्तः सुवासाः। सूषो नामास्य मृतो मर्त्येषु। तन्त्वाहम् तथा वेद। असावेहि। अग्निर्मे वाचि श्रुतः। वाग्हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। वायुर्मे प्राणे श्रुतः। प्राणो हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। सूर्यो मे चक्षुषि श्रुतः। चक्षुर्हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। चन्द्रमा मे मनसि श्रुतः। मनो हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। दिशो मे श्रोत्रे श्रुताः। श्रोत्रगुं हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। आपो मे रेतसि श्रुताः। रेतो हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। पृथिवी मे शरीरे श्रुता। शरीरगुं हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। ओषधि वनस्पतयो मे लोमसु श्रुताः। लोमानि हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। इन्द्रो मे बले श्रुतः। बलगुं हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। पर्जन्यो मे मूर्ध्नि श्रुतः। मूर्धा हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। ईशानो मे मन्द्यौ श्रुतः। मन्द्युर्हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। आत्मा म आत्मनि श्रुतः। आत्मा हृदये। हृदयम् मयि। अहममृते। अमृतम् ब्रह्मणि। पुनर्म आत्मा पुनरायुरागात्। पुनः प्राणः पुनराकूतमागात्। वैश्वानरो रश्मिभिर्वावृधानः। अन्तस्तिष्ठत्वमृतस्य गोपाः। प्रजापतिर्देवानसृजत। ते पाप्मना सन्दिता अजायन्त। तान् व्यद्यत्। यद्व्यद्यत्। तस्माद्विद्युत्। तमवृश्चत् यदवृश्चत् तस्माद्वृष्टिः तस्माद्यत्रैते देवते अभिप्राप्नुतः विचहैवास्य तत्र पाप्मानन्द्यतः वृश्चतश्च सैषामीमागुंसाग्निहोत्र एव सम्पन्ना। अथो आहुः सर्वे तु यज्ञक्रतुष्विति होष्यन्नप उपस्पृशेत् विद्युदसि विद्यमे पाप्मानमिति अथ हुत्वोपस्पृशेत् वृष्टिरसि वृश्च मे पाप्मानमिति यक्ष्यमानो वेष्ट्वा वा विचहैवास्यैते देवते पाप्मानन्द्यतः वृश्चतश्च अत्यगुंहोहारुलिः ब्रह्मचारिणे प्रश्नान् प्रोच्य प्रजिघाय परेहि प्लक्षन्दैयाम् पातिम् पृच्छा वेत्थ सावित्ता न वेत्त इति तमागत्य पप्रच्छ आचार्यो मा प्राहैषीत् वेत्थ सावित्रा न वेत्थ इति सहोवाच वेदेति स कस्मिन् प्रतिष्ठित इति परो रजसीति कस्तद्यत्परो रजा इति एष वावस परो रजा इति होवाच य एष तपति एषोऽर्वाग्रजा इति स कस्मिन् त्वेषजिति सत्यजिति किं तत्सत्यमिति तपजिति कस्मिन्नु तपजिति बलजिति किं तद्बलमिति प्राणजिति मास्मत्प्राणमतिपृच्छदिति माचार्योऽब्रवीदिति होवाच ब्रह्मचारी स होवाच प्लक्षो दय्याम् पातिः यद्वै ब्रह्मचारिन् प्राणमत्यप्रक्ष्यः मूर्धा ते व्यपतिष्यत् अहमुत आचार्याच्छ्रेयान् भविष्यामि यो मा सावित्रे समवादिष्टेति तस्मात् सावित्रेण संवदेत स यो ह वै सावित्रम् विदुषा सावित्रे संवदते सः अस्मिन् श्रियम् दधाति अनुहवा अस्मा असौ तपन् श्रियम् मन्यते अन्वस्मै श्रेस्तपो मन्यते अन्वस्मै तपो बलम् मन्यते अन्वस्मै बलम् प्राणम् मन्यते स यदाह संज्ञानम् विज्ञानम् दर्शा दृष्टेति एष एव तत्। अथ यदाह प्रस्तुतम् विष्टुतगुम् सुता सुन्वतीति एष एव तत्। एष ह्येव तान्यहानि एष रात्रयः। अथ यदाह चित्रः केतुर्दाता प्रदाता सविता प्रसविताभिशास्तानुमन्तेति एष एव तत्। एष ह्येव तेऽह्नो मुहूर्ताः एष रात्रेः। अथ यदाह पवित्रम् पवयिष्यन् सहस्वान् सहीरानरुणोरुणरजा इति एष देव तत्। एष ह्येव तेऽर्धमासाः एष मासाः। अथ यदाह अग्निष्टोममुग्ध्योऽग्निरऋतुः प्रजापतिः संवत्सरजिति एष एव तत्। एष ह्येव ते यज्ञक्रतवः एष ऋतवः एष संवत्सरः। अथ यदाह इदानीं तदानीमिति एष एव तत्। एष ह्येव ते मुहूर्तानां मुहूर्ताः जनको ह वै देहः अहोरात्रैः समाजगाम तगुंहोचुः यो वा अस्मान् वेद विजहत्पाप्मानमेति। सर्वमायुरेति। अभिस्वर्गम् लोकम् जयति। नास्यामुष्मिन् लोकेऽन्नम् क्षीयत इति। विजगद्ध वै पाप्मानमेति। सर्वमायुरेति। अभिस्वर्गम् लोकम् जयति। नास्यामुष्मिन् लोकेऽन्नम् क्षीयते। य एवम् वेद। अहीनाहाश्वत्थ्यः। सावित्रम् विदाञ्चकार। सह गुंसो हिरण्मयो भूत्वा स्वर्गम् लोकमिजाय। आदित्यस्य सायुज्यम्। अगुंसो ह वै हिरण्मयो भूत्वा स्वर्गम् लोकमेति। आदित्यस्य सायुज्यम्। य एवम् वेद। देवभागो ह श्रौतर्षः। सावित्रम् विदाञ्चकार। तगुं हवाह दृश्यमानाभ्युवाच। सर्वम् बत गौतमो वेद। यः सावित्रम् वेदेति। स होवाच। कैषा वागसीति। अयमहगुं सावित्रः। देवानामुत्तमो लोकः। गुह्यम् महो बिभ्रदिति। एतावतिह गौतमः। यज्ञोपवीतम् कृत्वाधो निपपात। नमो नमजिति। स होवाच। मा भैषीर्गौतमा। जितो वैते लोकजिति। तस्माद्येके च सावित्रम् विदुः। सर्वे ते जितलोकाः। स यो ह वै सावित्रस्याष्टाक्षरम् पदग्श्रियाभिषिक्तम् वेद। श्रिया हैवाभिषिच्यते। ऋणिरिति द्वे अक्षरे। सूर्यजिति त्रीणि। आदित्यजिति त्रीणि। एतद्वै सावित्रस्याष्टाक्षरम् पदग्श्रियाभिषिक्तम्। य एवम् वेद। श्रिया हैवाभिषिच्यते। तदेतदृचाभ्युक्तम्। ऋचो अक्षरे परमे व्योमन्। यस्मिन् देवा अधिविश्वे निषेदुः। यस्तन्न वेद किमृचा करिष्यति। य इत्तद्विदुस्त इमे समासत इति। न हवादेतस्यर्चा न यजुषा न साम्नार्थोऽस्ति। यः सावित्रम् वेद। तदेतत्पर्यद्देव चक्रम्। आर्द्रम् पिन्वमानज्ञः स्वर्गे लोकजेति। विजहद्विश्वा भूतानि सम्पश्यत्। आर्द्रो ह वै पिन्वमानः स्वर्गे लोक एति। विजहन् विश्वा भूतानि सम्पश्यन्। य एवम् वेद। शूषो ह वै वार्ष्णेयः। आदित्येन समाजगाम। तगुं होवाच। एहि सावित्रम् विद्धि। अयम् वै स्वर्ग्योऽग्निः पारजिष्णुरमृतात् सम्भूतजिति। एष वावस सावित्रः। य एष तपति। ये हि माम् विद्धि। इति हैवैनन्तदुवाच। इयम् वावसरघा। तस्या अग्निरेव सारघम् मधु। या एताः पूर्वपक्षा परपक्षयोरात्रयः। ता मधुकृतः। यान्यहानि ते मधुवृषाः। स यो हवाजेता मधुकृतश्च मधुवृषागश्च वेद। कुर्वन्ति हास्यैता अग्नौ मधु। नास्येष्टापूर्तम् धयन्ति। अथ यो न वेद। न हास्यैता अग्नौ मधु कुर्वन्ति। धयन्त्यस्येष्टापूर्तम्। यो हवा अहोरात्राणान्नामधेयानि वेद। नाहोरात्रेष्वार्तिमार्च्छति। संज्ञानम् विज्ञानम् दर्शा दृष्टेति। एतावनुवाकौ पूर्वपक्षस्याहोरात्राणान्नामधेयानि। प्रस्तुतम् विष्टुतकुम् सुता संवतीति। एतावनुवाकावपरपक्षस्याहोरात्राणान्नामधेयानि। नाहोरात्रेष्वार्तिमार्चति। य एवं वेद यो ह वै मुहूर्तानान्नामधेयानि वेद न मुहूर्तेष्वार्तिमार्चति। चित्रः केतुर्दाता प्रदाता सविता प्रसविताभिशास्तानुमन्तेति। एतेऽनुवाका मुहूर्तानान्नामधेयानि न मुहूर्तेष्वार्तिमार्चति। य एवं वेद यो ह वा अर्धमासानाम् च मासानाम् च नामधेयानि वेद नार्धमासेषु न मासेष्वार्तिमार्चति। पवित्रम् पवयिष्यन् सहस्वान् सहीरानरुणोरुणरजा इति। एतेऽनुवाका अर्धमासानाम् च मासानाम् च नामधेयानि नार्धमासेषु न मासेष्वार्तिमार्चति। य एवं वेद यो ह वै यज्ञक्रतूनाम् चर्तूनाम् च संवत्सरस्य च नामधेयानि वेद न यज्ञक्रतुषु नर्तुषु न संवत्सर आर्तिमार्चति। अग्निष्टोमभुक्ष्योऽग्निरऋतुः प्रजापतिः संवत्सरजिति। एतेऽनुवाका यज्ञक्रतूनाम् चर्तूनाम् च संवत्सरस्य च नामधेयानि न यज्ञक्रतुषु नर्तुषु न संवत्सर आर्तिमार्चति। य एवं वेद यो ह वै मुहूर्तानाम् मुहूर्तान् वेद न मुहूर्तानाम् मुहूर्तेष्वार्तिमार्चति। इदानीम् तदानीमिति। एते वै मुहूर्तानाम् मुहूर्ताः न मुहूर्तानाम् मुहूर्तेष्वार्तिमार्चति। य एवं वेद अथो यथा क्षेत्रज्ञो भूत्वानुप्रविश्यान्नमत्ति एवमेवैतान् क्षेत्रज्ञो भूत्वानुप्रविश्यान्नमत्ति। स एतेषामेव स लोकतागुंसायुज्यमश्नुते अपपुनर्मृत्युञ्जयति। य एवं वेद कश्चिद्धवा अस्माल्लोकात् प्रेत्य आत्मानं वेद अयमहमस्मीति। कश्चित् स्वल्लोकम् न प्रतिप्रजानाति। अग्निमुग्धो हैव धूमता अन्तः स्वल्लोकम् न प्रतिप्रजानाति। अथ यो हैवैतमग्निगुं सावित्रम् वेद स देवास्माल्लोकात् प्रेत्य आत्मानं वेद अयमहमस्मीति। स स्वल्लोकम् प्रतिप्रजानाति। एष उवेवैनम् तत्सावित्रः स्वर्गम् लोकमभिवहति। अहोरात्रैर्वा इदगुं सयुद्भिः क्रियते इति रात्राय दीक्षिषत इति रात्राय व्रतमुपागुरिति। तानिहानेवं विदुषः अमुष्मिन् लोके शेवधिन्धयन्ति भीतगुं हैव स शेवधिमनुपरैति। अथ यो हैवैतमग्निगुं सावित्रम् वेद तस्य हैवाहोरात्राणि अमुष्मिन् लोके शेवधिन्नधयन्ति अधीतगुं हैव स शेवधिमनुपरैति। भरद्वाजो हत्रिभिरायुर्ब्रह्मचर्यमुवास तगुं हजेर्निग्रस्थविरगुं शयानम्। इन्द्रगुपव्रज्योवाच भरद्वाज यत्ते चतुर्थमायुर्दद्याम् किमेनेन कुर्या इति। ब्रह्मचर्यमेवैनेन चरेयमिति होवाच। तगुं हत्रीन् गिरिरूपान् विज्ञातानि वदर्शयाञ्चकार तेषागुं हैकैकस्मान् मुष्टिना ददे। स होवाच भरद्वाजेत्यामन्त्र्य वेदा वाजेते अनन्ता वै वेदाः। एतद्वा एतैस्त्रिभिरायुर्भिरन्ववोचताः। अथ त इतरदनुनोक्तमेव। ये हीमम् विद्धि अजम् वै सर्वविद्येति। तस्मै हैतमग्निगुं साभित्रमुवाच। तगुं सविधित्वा अमृतो भूत्वा स्वर्गम् लोकमिजाय आदित्यस्य सायुज्यम् अमृतो हैव भूत्वा स्वर्गम् लोकमेति आदित्यस्य सायुज्यम्। य एवं वेद एषो एव त्रयी विद्या। यावन्तगुं हवै त्रय्या विद्यया लोकम् जयति तावन्तम् लोकम् जयति। य एवं वेद अग्नेर्वा एतानि नामधेयानि। अग्नेरेव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद वायोर्वादेतानि नामधेयानि। वायोरेव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद इन्द्रस्य वादेतानि नामधेयानि। इन्द्रस्यैव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद बृहस्पतेर्वा एतानि नामधेयानि। बृहस्पतेरेव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद प्रजापतेर्वा एतानि नामधेयानि। प्रजापतेरेव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद ब्रह्मणो वा एतानि नामधेयानि। ब्रह्मण एव सायुज्यगुं स लोकतामाप्नोति। य एवं वेद स वा एषोऽग्निरपक्षपुच्छो वायुरेव तस्याग्निर्मुखम् असावादित्यः शिरः। स यदेते देवते अन्तरेण तत्सर्वगुं सीव्यति तस्मात् सावित्रः।